अथ एकविंशोऽध्यायः श्रीसद्गुरुर्वाच आसीदनूपमो नाम सर्वसद्गुणसंयुतः सनातनस्य भक्तस्य कनिष्ठ सोदरो महान् कृष्णचैतन्यदेवस्य कृपया श्रीवनं गतुं भ्रातरौ संस्मरन् नित्यं लेभे विरहवेदना सौभ्रात्रं दर्शयन् सद्यः सकुटुम्बस्त्वनूपमः प्रतस्थे श्रीवनं धीरो विरक्तो विजितेन्द्रियः स महात्मा रामभक्तः प्रयागं प्राप्य वैष्णवः पादयात्रा परिश्रान्तः प्राप वै परमं पदं तत्पुत्रो जीवदेवस्तु संस्कृत्य पितरं ततः त्वरया श्रीवनं प्राप्य पितृव्यौ शरणं गतः जीवदेवं महाप्राज्ञं बालकं सप्तहायनं कृपया सान्त्वयामास विरक्तोऽपि सनातनः उपनीतो यथा शास्त्रं जीवदेवो महामतिः लब्ध्वा वैष्णवदीक्षाञ्च शुशुभे ब्रह्मतेजसा रूपदेवं उपाश्रित्य सर्वशास्त्राण्यधीत्य च अचिरेणैव कालेन ह्यभवत् विदुषां वरः कदाचित् पण्डितः कश्चित् कुर्वन् दिग्विजयं क्रमात् प्राप्य बृन्दावनं तत्र रूपदेवं ददर्श च आहूतो रूपदेवस्तु ददौ विजयपत्रिकां तेन शास्त्रविवादाय विरक्तो वैष्णवोत्तमः ततस्तु पण्डितो हृष्टः रूपदेवो जितो मया इति प्रजल्पन् सर्वत्र चचार यमुनावने तं दृष्ट्वा जीवदेवस्तु गुरुनिन्दा समाकुलः तं पण्डितं जिगायाशु शास्त्रवादेन लीलया तम् आनीय महाधीरः पण्डितं स्वपराजितं स्वगुरुं वन्दयामास जीवदेव सतां वरः तद्दृष्ट्वा रूपदेवस्तु विमुखो यशसि स्वके सहसा कुपितः प्राह जीवदेवं कृतांजलिं रूपदेव उवाच कामिनीं काञ्चनं त्यक्त्वा कीर्तिमिच्छसि दुर्मते त्वं नार्हसि मया वासं तस्मिन् बृन्दावने शुभे विरक्तानां वैष्णवानां सदा कृष्णैकचेतसां किं वा शास्त्रविवादेन वसतां श्रीवने मुदा विद्यायाः परमं लक्ष्यं कृष्णनामानुकीर्तनं तत्यक्त्वा शास्त्रवादेन यशसा वापि किं फलम् अनित्यस्य शरीरस्य यशोलाभेन किं फलम् अनामरूपो जीवस्तु न निन्दा तस्य न स्तुतिः श्रीसद्गुरुर्वाच एवं वदन्तं कुपितं रूपदेवं तथा महान् जीवं च विनतं दृष्ट्वा जगाद च सनातनः सनातन उवाच यशोलाभेन नानेन पण्डितोऽयं पराजितः त्वत्कीर्तिस्थापनायैव कृतो वादो महामते गुरुभक्तिः कारणं हि जीवदेवस्य रूपका क्षमस्व त्वं बालकं तं कृपया शिष्यवत्सला श्रीसद्गुरुर्वाच इति भ्रात्रा महाभागः सान्त्वितः प्रेमपूर्वकम् आनीय जीवदेवं तं लालयामास सादरं तेषां यशसि वैमुख्यं कृष्णभक्तिञ्च वीक्ष सः पण्डितोऽपि विवेकं च लेभे भक्तिं जनार्दने विद्यायाः परमो लाभो भगवद्गुणवर्णनं तन्न जानन्ति वै मूर्खा दाम्भिकाः प्राज्ञमानिनः महात्मानस्तु सततं त्यक्त्वा व्यर्थप्रजल्पनं कालक्षेपं प्रकुर्वन्ति श्रीकृष्णस्मरणेन हि जीवदेवो महात्मा तु
वसन् बृंदावने सदा राधा मुकुंद कैंकर्यं चकार प्रेम पूर्वकं कृष्ण चैतन्य हृदयं कृष्ण लीला रसात्मकं विवेद सर्वं शास्त्रं च रूपदेवेन शिक्षिता चक्रे नानाविधं काव्यं कृष्ण कीर्तन तत्परः श्रीमद्भागवत व्याख्यां रसिगानन्ददायिनीं एवं बृंदावने नित्यं उवास रसिगोत्तमः राधा गोविंद युगलं कीर्तयन् संस्मरन् सदा जीवदेवस्य चरितं कृष्ण प्रेम विवर्धनं शृणुयात् श्रावयेत् नित्यं भक्तिपूर्वं च वैष्णवः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविंदा गोविंदा इति श्री श्री कृष्ण प्रेमी महाप्रभु विरचितायां श्री वैष्णव संहितायां चतुर्थ भागे जीवदेव चरितं नाम एकविंशोऽध्यायः जय बोलो प्रेमी केंद्र सद्गुरुनाथ महाराज की जय।